श्रीहरये नमः। एकादशोऽध्यायः। श्रीभगवानुवाच बद्धः मुक्तः इति व्याख्या गुणतः मे न वस्तुतः गुणस्य मायामूलत्वात् न मे मोक्षः न बन्धनं शोकमोहौ सुखं दुःखं देह आपत्तिश्च मायया स्वप्नः यदा आत्मनः ख्यातिः संसृतिः न तु वास्तवी विद्या अविद्ये मम तनु विद्धि उद्धव शरीरिणां मोक्षबन्धकरी च आद्ये मायया मे विनिर्मिते एकस्य एव मम अंशस्य जीवस्य एव महामते बन्धः अस्य अविद्यया अनादिः विद्यया च तथा इतरः। अथ बद्धस्य मुक्तस्य वैलक्षण्यं वदामि ते विरुद्धधर्मिणः तात स्थितयोः एकधर्मिणी सुपर्णौ एतौ सदृशौ सखायौ यदृच्छया एतौ कृतनीडौ च वृक्षे एकः तयोः खादति पिप्पलान्नम् अन्यः निरन्ने अपि बलेन भूयान् आत्मानम् अन्यं च स वेद विद्वान् पिप्पल अधः न तु पिप्पल अधः यो अविद्यया युक् स तु नित्यबद्धः विद्यामयः यः स तु नित्यमुक्तः देहस्थो अपि न देहस्थः विद्वान् स्वप्नात् यथा उत्थितः अदेहस्थः अपि देहस्थः कुमतिः स्वप्नदृक् यथा इन्द्रियैः इन्द्रियार्थेषु गुणैः अपि गुणेषु च गृह्यमाणेषु अहं कुर्यात् न विद्वान् यस्तु अविक्रियः दैवादीने शरीरे अस्मिन् गुणभाव्येन कर्मणा वर्तमानः बुधः तत्र कर्ता अस्मि इति निबध्यते। एवं विरक्तः शयने आसन अटन मज्जने दर्शन स्पर्शन घ्राण भोजन श्रवणादिषु न तथा बध्यते विद्वान् तत्र तत्र आदयन् गुणान् प्रकृतिस्थः अपि असंसक्तः यथा कं सविता अनिलः वैशारद्य ईक्षया असङ्गशितया छिन्नसंशयः प्रतिबुद्ध इव स्वप्नात् नानात्वात् मे निवर्तते यस्य स्युः वीतसङ्कल्पाः प्राणेन्द्रिय मनोदियां वृत्तयः स विनिर्मुक्तः देहस्थः अपि हि तद्गुणैः यस्य आत्मना हिंस्यते हिंस्रैः येन किञ्चित् यदृच्छया अर्च्यते वा क्वचित् तत्र न व्यतिक्रियते बुधः न स्तुवीत न निन्देत कुर्वतः साधु असाधु वा वदतः गुणदोषाभ्यां वर्जितः समदृक्मुनिः न कुर्यात् न वदेत किञ्चित् न ध्यायेत् साधु असाधु वा आत्मा रामः अनया वृत्त्या विचरेत् जडवत्मुनिः शब्दब्रह्मणि निष्णातः न निष्णायात् परे यदि शमः तस्य शमफलः हि अधेनुम् इव रक्षतः गां दुग्धदोहाम् असतीं च भार्यां देहं पराधीनमसत्प्रजां च वित्तं तु अतीर्तीकृतम् अङ्गवाचं हीनं मया रक्षति दुःखदुःखी यस्यां मे पावनम् अङ्गकर्म स्थिति उद्भव प्राणनिरोधम् अस्य लीलावतारयीप्सितजन्म वा स्यात् वन्द्यां गिरं तां बिभ्र्यात् न धीरः एवं जिज्ञासया अपोह्य नानात्वभ्रममात्मनि उपारमेत विरजं मनः मयि अर्प्य सर्वगे यदि अनीशः धारयितुं मनः ब्रह्मणि निश्चलं मयि सर्वाणि कर्माणि निरपेक्षः समाचर श्रद्धालुः मे कथाः शृण्वन् सुभद्राः लोकपावनीः गायन् अनुस्मरन् कर्म जन्म च अभिनयन् मुहुः मदर्थे धर्मकामार्थान् आचरन् मदपाश्रयः लभते निश्चलां भक्तिं मयि उद्धव सनातने सत्सङ्गलब्धया भक्त्या मयि मांस उपासिता स वै मे दर्शितं सद्भिः अञ्जसा विन्दते पदम् उद्धव उवाच साधुः तव उत्तमश्लोक मतः कीदृग्विधः प्रभो भक्तिस्त्वयि उपयुज्येत कीदृशी सद्भिः आदृता एतत् मे पुरुष अध्यक्ष लोक अध्यक्ष जगत्प्रभो प्रणताय अनुरक्ताय प्रपन्नाय च कथ्यतां त्वं ब्रह्म परमं यो व्योमः पुरुषः प्रकृतेः परः अवतीर्णः असि भगवन् स्वेच्छा उपात पृथक् वपुः
श्रीभगवानुवाच कृपालुः अकृतद्रोहः तितिक्षुः सर्वदेहिनां सत्यसारः अनवद्यात्मा समः सर्व उपकारकः कामैः अगतदीः दान्तः मृदुः शुचिः अकिञ्चनः अनीहः मितभुक्शान्तः स्थिरः मत्सरणः मुनिः अप्रमत्तः गभीरात्मा धृतिमान् जितषड्गुणः अमानीमानदः कल्पः मैत्रः कारुणिकः कविः आज्ञाय एवं गुणान् दोषान् मया आदिष्टानपि स्वकान् धर्मान् संत्यज्य स यः सर्वान् मां भजेत स सत्तमः ज्ञात्वा अज्ञात्वा अत एवैमां यावान् यश्च अस्मि यादृशः भजन्ति अनन्यभावेन ते मे भक्ततमाः मताः मल्लिङ्गं मद्भक्तजनदर्शन स्पर्शन अर्चनं परिचर्यास्तुतिः प्रह्व गुणकर्मानुकीर्तनम् मत्कथाश्रवणे श्रद्धा मद अनुध्यानम् उद्धव सर्वलाभ उपहरणं दास्येन आत्मनिवेदनं मज्जन्मकर्मकथनं मम पर्व अनुमोदनं गीतताण्डववादित्र गोष्ठीभिः मद्गृह उत्सवः यात्रा बलिविधानं च सर्ववार्षिकपर्वसु वैदिकी तान्त्रिकी दीक्षा मदीय व्रतधारणं मम अर्चास्थापने श्रद्धा स्वतः संहत्य च उद्यमः उद्यान उपवन आक्रीड पुरमन्दिरकर्मणि सम्मार्जन उपलेपाभ्यां सेकमण्डलवर्तनैः गृह शुश्रूषणं मह्यं दासवत् यद् अमायया अमानित्वम् अदम्भित्वं कृतस्य अपरिकीर्तनम् अपि दीपावलोकं मे न उपयुज्यात् निवेदितं यद् इष्टतमं लोके यच्च अतिप्रियम् आत्मनः तत् निवेदयेत् मह्यं तद् अनन्त्याय कल्पते सूर्यो अग्नि ब्राह्मणः गावः वैष्णवः खं मरुज्जलं भूः आत्मा सर्वभूतानि भद्र पूजापदानि मे सूर्ये तु विद्ययात्रय्या हविषा अग्नौ यजेत माम् आतिथ्येन तु विप्र अग्रये गोषु अङ्गयवसादिना वैष्णवे बन्धुसत्कृत्या हृदीखे ध्याननिष्ठया वायौ मुख्यधिया तोये द्रव्यैः तोयपुरस्कृतैः स्तण्डिले मन्त्रहृदयैः भोगैः आत्मनि क्षेत्रज्ञं सर्वभूतेषु समत्वेन यजेत माम् दिष्णियेषु येषु इति मद्रूपं शङ्खचक्रगदाम्बुजैः युक्तं चतुर्भुजं शान्तं ध्यायन् अर्चेत् समाहितः इष्टापूर्तेन मामेवं यः यजेत समाहितः लभते मयि सद्भक्तिं मत्स्मृतिः साधुसेवया प्रायेण भक्तियोगेन सत्सङ्गेन विना उद्धव न उपायः विद्यते सद्रयं प्रायणं हि सताम् अहम् अथ एतत् परमं गुह्यं शृण्वतः यदुनन्दन सुगोप्यम् अपि वक्ष्यामि त्वं मे भृत्यः सुहृत्सखा इति श्रीमद्भागवते महापुराणे पारमहंससंहितायाम् 11 स्कन्धे 11 श्रीहरये नमः। अथ 12 श्रीभगवानुवाच न रोदयति मां योगः न साङ्ख्यं धर्म एव च न स्वाध्यायः तपः त्यागः न इष्टापूर्तं न दक्षिणा व्रतानि यज्ञः छन्दांसि तीर्थानि नियमाः यमाः यथा अवरुन्धे सत्सङ्गः सर्वसङ्ग अपहः हि माम् सत्सङ्गेन हि दैतेयाः यातु दाना मृगाः खगाः गन्धर्व अप्सरसः नागाः सिद्धाश्चारणगुह्यकाः विद्याधरा मनुष्येषु वैश्याः शूद्राः स्त्रियो अन्त्यजाः रजस्तमप्रकृतयः तस्मिन् युगे अनग बहवः मत्पदं प्राप्ताः त्वाष्ट्रकायादव आदयः वृषपर्वा बलिः बाणः मयश्च
अथ विभीषणः सुग्रीवः हनुमान् ऋक्षः गजः गृध्रः मणिक्पतः व्याधः कुब्जा व्रजे गोप्यः यज्ञपत्न्यः तथा अपरे ते न श्रुतिगणाः न उपासित महत्तमाः अव्रत अतप्ततपसः सत्सङ्गात् माम् उपागताः केवलेन हि भावेन गोप्यः गावः नगा मृगाः ये अन्ये मूढधियः नागाः सिद्धाः मां ईयुः अंजसा यं न योगेन सांख्येन दानव्रत तपो अध्वरैः व्याख्या स्वाध्याय संन्यासैः प्राप्नुयात् यत्नवानपि रामेण सार्धं मथुरां प्रणीते श्वाफल्किना मयि अनुरक्तचित्ताः विगाढभावेन न मे वियोग तीव्र आदयः अन्यं न ददृशुः सुखाय तास्ताः क्षपाः प्रइष्टतमेन नीताः मया एव वृन्दावनगोचरेण क्षणार्धवत्ताः पुनर्ह अङ्गतासां हीना मया कल्पसमा बभूवुः ताः न अविदन् मयि अनुषङ्गबद्ध धियः स्वम् आत्मानम् अधः तथा इदं यथा समादौ मुनयः अब्दितो ये नद्यः प्रविष्टा इव नामरूपे मत्कामाः रमणं जारम् अस्वरूपविदः अबलाः ब्रह्म मां परमं प्रापुः सङ्गात् शतसहस्रशः तस्मात् त्वम् उद्धवः उत्सृज्य चोदनां प्रतिचोदनां प्रवृत्तं च निवृत्तं च श्रोतव्यं श्रुतमेव च माम् एकमेव शरणम् आत्मानं सर्वदेहिनां याहि सर्वात्मभावेन मया स्या हि अकुतो भयः उद्धव उवाच संशयः शृण्वतो वाचं तव योगेश्वरेश्वर न निवर्तत आत्मस्थः येन भ्राम्यति मे मनः श्रीभगवानुवाच स एष जीवः विवरप्रसूतिः प्राणेन घोषेण गुहां प्रविष्टः मनोमयं सूक्ष्मम् उपेत्य रूपं मात्रा स्वरः वर्ण इति स्तविष्टः यथा अनलः के अनिलबन्धुः ऊष्मा बलेन दारुणि अधिमध्यमानः अणुः प्रजातः हविषा समिद्यते तथैव मे व्यक्तिः इयं हि वाणी एवं गतिः कर्मगतिः विसर्गः घ्राणः रसः दृक् स्पर्श श्रुतिश्च सङ्कल्पविज्ञानमथ अभिमानः सूत्रं रजसत्त्वतमो विकारः अयं हि जीवः त्रिवृद् अब्जयोनिः अव्यक्त एकः वयसा स आद्यः विश्लिष्टशक्तिः बहुधा इव भाति बीजानि योनिं प्रतिपद्य यद्वत् यस्मिन् इदं प्रोतमशेषमोत्थं पटः यथा तन्तुवितानसंस्थः य एष संसारतरुः पुराणः कर्मात्मकः पुष्पफले प्रसूते द्वे अस्य बीजे शतमूलः त्रिनाळः पञ्चस्कन्धः पञ्चरसप्रसूतिः दश एकशाकः सुपर्णनीडः त्रिवल्कलः द्विफलः अर्कं प्रविष्टः अदन्ति च एकं फलमस्य गृध्रा ग्रामे चरा एकमरण्यवासाः हंसाः य एकं बहुरूपमिज्जैः मायामयं वेद स वेदवेदम् ये एवं गुरु उपासनया एकभक्त्या विद्या कुठारेण शितेन धीरः विवृक्ष्य जीव आशयम् अप्रमत्तः सम्पद्य च आत्मानम् अथ त्यज अस्त्रम् इति श्रीमद्भागवते महापुराणे पारमहंससंहितायाम् 11 स्कन्धे 12 श्रीहरये नमः। अथ 13 श्रीभगवानुवाच सत्त्वं रजस्तम इति गुणाः बुद्धेः न च आत्मनः सत्त्वेन अन्यतमो हन्यात् सत्त्वं सत्त्वेन चैव हि सत्त्वात् धर्मः भवेत् वृद्धात् पुंसः मद्भक्तिलक्षणः सात्विक उपासया सत्त्वं ततः धर्मः प्रवर्तते धर्मः रजस्तमो हन्यात्
सत्त्ववृद्धिः अनुत्तमः आशु नश्यति तन्मूलः हि अधर्म उभये हते आगमः अपः प्रजाः देशकाल कर्म च जन्म च ध्यानं मंत्र अथ संस्कारः दश एते गुणहेतवः तत्तत् सात्विकम् एव येषां यद्यत् वृद्धाः प्रचक्षते निन्दन्ति तामसं तद्दत् राजसं तद् उपेक्षितं सात्विकानि एव सेवेत पुमान् सत्त्वविवृद्धये ततो धर्मः ततो ज्ञानं यावत् स्मृतिः अपोहनं वेणुसङ्घर्षजः वह्निः दग्ध्वा शाम्यति तद्वनम् एवं गुणव्यत्ययजः देहः शाम्यति तत्क्रियः उद्धव उवाच विदन्ति मर्त्याः प्रायेण विषयान् पदम् आपदां तथापि भुञ्जते कृष्ण तत्कथं श्वकर अजवत् श्रीभगवानुवाच अहम् इति अन्यथा बुद्धिः प्रमत्तस्य यथा हृदि उपसर्पति रजः घोरं ततो वैकारिकं मनः रजोयुक्तस्य मनसः संकल्पः स विकल्पकः ततो कामः गुणध्यानात् दुस्सहः स्यात् हि दुर्मतेः करोति कामवशगः कर्माणि अविजितेन्द्रियः दुःख उदर्काणि सम्पश्यन् रजो वेग विमोहितः रजस्तमोभ्यां यदपि विद्वान् विक्षिप्तदीहि पुनः अतन्द्रितः मनः युञ्जन् दोषदृष्टिः न सज्जते अप्रमत्तः अनुयुञ्जीत मनः मयि अर्पयन् शनैः अनिर्विण्णः यथा कालं जितश्वासः जित आसनः एतावान् योग आदिष्टः मत्शिष्यैः सनकादिभिः सर्वतो मन आकृष्य मयि अद्दा आवेशते यथा उद्धव उवाच यदा त्वं सनकादिभ्यः येन रूपेण केशव योगमादिष्टवान् एतद् रूपमिच्छामि वेदितुम् श्रीभगवानुवाच पुत्राः हिरण्यगर्भस्य मानसाः सनकादयः पप्रच्छुः पितरं सूक्ष्मां योगस्य एकान्तिकीं गतिं सनकादय ऊचुः गुणेषु आविशते चेतः गुणाः चेतसि च प्रभो कथम् अन्योन्यसंत्यागः मुमुक्षोः अति तितीर्षोः श्रीभगवानुवाच एवं पृष्टः महादेवः स्वयंभूः भूतभावनः ध्यायमानः प्रश्नबीजं न अभ्यपद्यत कर्मदीः स माम् अचिन्तयद्देवः प्रश्नपारतितीर्षया तस्य अहं हंसरूपेण सकाशम् अगमं तदा दृष्ट्वा मां ते उपव्रज्य कृत्वा पादाभिवन्दनं ब्रह्माणम् अग्रतः कृत्वा पप्रचुः को भवान् इति अहं मुनिभिः पृष्टः तत्त्वजिज्ञासुभिः तदा यद् अवोचम् अहं तेभ्यः तद् उद्धव निबोध मे वस्तुनः यदि अनानात्वम् आत्मनः प्रश्न ईदृशः कथं घटेत वः विप्राः भक्तुः वा मे कः आश्रयः पंचात्मकेषु भूतेषु समानेषु च वस्तुतः को भवानिति वः प्रश्नः वाचारम्भः हि अनर्थकः मनसा वचसा दृष्ट्या गृह्यते अन्यैः अपि इन्द्रियैः अहमेव न मत्तः अन्यत् इति बुद्ध्यध्वम् अंजसा गुणेषु आविशते चेतः गुणाः चेतसि च प्रजाः जीवस्य देहे उभयं गुणश्चेतः मदात्मनः गुणाः चेतः मदात्मनः गुणेषु च गुणेषु च आविशच्चित्तम् अभीक्ष्णं गुणसेवया गुणाश्च चित्तप्रभवाः मद्रूप उभयं त्यजेत् जाग्रत् स्वप्न सुषुप्तं च गुणतः बुद्धिवृत्तयः तासां विलक्षणः जीवः साक्षित्वेन विनिश्चितः यर्हि संसृतिबन्धः अयम् आत्मनः गुणवृत्तिदः मयि तुर्ये स्थितः जह्यात् त्यागः तद्गुणचेतसाम् अहङ्कारकृतं बन्धम् आत्मनः अर्थविपर्ययम्
विद्वान् निर्विद्य संसार चिन्तां तुर्ये स्थितः त्यजेत् यावत् नाना अर्थदीः पुंसः न निवर्तेत युक्तिभिः जागर्ति अपि स्वपन् अज्ञः स्वप्ने जागरणं यथा असत्वात् आत्मनः अन्येषां भावानां तत्कृताभिधां गतयः हेतवः च अस्य मृषा स्वप्नदृशो यथा यः जागरे बहिः अनुक्षणधर्मिणः अर्थान् भुङ्क्ते समस्तकरणैः हृदि तत्सदृक्षान् स्वप्ने सुषुप्त उपसंहरते स एकः स्मृति अन्वयात् त्रिगुणवृत्तिदृक् इन्द्रिय ईशः एवं विमृश्य गुणतः मनसः त्रयवस्था मन्मायया मयि कृता इति निश्चित अर्थाः सञ्चिद्यहार्दम् अनुमान सद् उक्ति तीक्ष्ण ज्ञानासिना भजत माम् अखिल संशय आदिम् इच्छेत विभ्रमम् इदं मनसः विलासं दृष्टं विनष्टम् अतिलोलम् अलातचक्रं विज्ञानमेकं मुरुदा इव विभाति माया स्वप्नः त्रिधा गुणविसर्गकृतः विकल्पः दृष्टिं ततः प्रतिनिवर्त्य निवृत्ततृष्णः तूष्णीं भवेत् निजसुख अनुभवः निरीहः सन्दृश्यते क्वाच यदि इदम् अवस्तु बुद्ध्या त्यक्तं भ्रमाय न भवेत् स्मृतिः आनिपातात् देहं च नश्वरम् अवस्थितम् उत्थितं वा सिद्धः न पश्यति यतः अद्य गमत्स्वरूपं दैवात् अपेतम् उत दैववशात् उपेतं वासः यथा परिकृतं मदिरामदान्धः देहः अपि दैववशगः खलु कर्म यावत् स्व आरम्भकं प्रति समीक्षत एव स असुः तं स प्रपञ्चम् अधिरूढ समाधियोगः स्वाप्नं पुनर्न भजेत प्रतिबुद्धवस्तुः मया यदुक्तं वः विप्राः गुह्यं यत् सांख्ययोगयोः जानीत माम् आगतं यज्ञं युष्मद्धर्मविवक्षया अहं योगस्य सांख्यस्य सत्यस्य ऋतस्य तेजसः पर अयनं द्विजश्रेष्ठाः श्रियकीर्तेः दमस्य च मां भजन्ति गुणाः सर्वे निर्गुणं निरपेक्षकं सुहृदं प्रियम् आत्मानं साम्य असंग आदयः गुणाः इति मे छिन्न संदेहाः मुनेः सनकादयः सभाजयित्वा परया भक्त्या अगृणत संस्तवैः तैः अहं पूजितः सम्यक् संस्तुतः परमऋषिभिः प्रतीयाय स्वकं धाम पश्यतः परमेष्ठिनः इति श्रीमद्भागवते महापुराणे पारमहंससंहितायाम् 11 स्कन्धे 13 श्रीहरये नमः। 14 उद्धव उवाच वदन्ति कृष्णश्रेयांसि बहूनि ब्रह्मवादिनः तेषां विकल्पप्राधान्यम् उत अहो एकमुख्यता भवता उदाहृतः स्वामिन् भक्तियोगः अनपेक्षितः निरस्य सर्वतः संगं येन त्वयि आविशेत् मनः। श्रीभगवानुवाच कालेन नष्टाः प्रलये वाणी इयं वेदसंहिता मया आदौ ब्रह्मणे प्रोक्ताः धर्मः यस्यां मदात्मकः तेन प्रोक्ता च पुत्राय मनवे पूर्वजाय सा ततो भृगु आदयः अगृह्णन् 7 ब्रह्मर्षयः तेभ्यः पितृभ्यः तत्पुत्राः देवदानवगुह्यकाः मनुष्याः सिद्धगन्धर्वाः स विद्याधरचारणाः किन्देवा किन्नरा नागाः रक्षः किं पुरुषादयः बह्व्यः तेषां प्रकृतयः रजः सत्त्वतमो भुवः याभिः भूतानि विद्यन्ते भूतानां मतयः तथा यथा प्रकृति सर्वेषां चित्रावाचः स्रवन्ति एवं प्रकृतिवैचित्र्यात् विद्यन्ते मतयः नृणां पारम्पर्येण केषाञ्चित्
पाखण्डमतयः अपरे मन्मायामोहितधियः पुरुषाः पुरुषऋषभ श्रेयो वदन्ति अनेक अन्तं यथा कर्म यथा रुचि धर्मं एके यशश्च अन्ये कामं सत्यं दमं शमम् अन्ये वदन्ति स्वार्थं वा ऐश्वर्यं त्यागभोजनं केचिद् यज्ञतपोदानं व्रतानि नियमान् यमान् आद्यन्तवन्त एव येषां लोकाः कर्मविनिर्मिताः दुःख उदर्काः तमोनिष्ठाः क्षुद्र आनन्दाः शुचार्पिताः मयि अर्पित आत्मनः सभ्य निरपेक्षस्य सर्वतः मया आत्मना सुखं यत्तत् कुतः स्यात् विषयात्मनाम् अकिञ्चनस्य दान्तस्य शान्तस्य समचेतसः माया सन्तुष्टमनसः सर्वाः सुखमयादिशः न पारमेष्ट्यं न महेन्द्रधिष्ण्यं न सार्वभौमं न सरसाधिपत्यं न योगसिद्धिः अपुनर्भवं वा मयि अर्पित आत्मा इच्छति मद्विना अन्यत् न तथा मे प्रियतम आत्मयोनिः न शङ्करः न च सङ्कर्षणः न श्रीः न एव आत्मा च यथा भवान् निरपेक्षं मुनिं शान्तं निर्वैरं समदर्शनम् अनुव्रजामि अहं नित्यं पूयेय इति अङ्घ्रिरेणुभिः निष्किञ्चनाः मयि अनुरक्तचेतसः शान्ताः महान्तः अखिलजीववत्सलाः कामैः अनालब्धधियः जुषन्ति यत् तन्नैरपेक्ष्यं न विदुः सुखं मम बाध्यमानो अपि मद्भक्तः विषयैः अजितेन्द्रियः प्रायः प्रगल्भया भक्त्या विषयैः न अभिभूयते यथा अग्निः सुसमृद्ध अर्चिः करोति येदांसि भस्मसात् तथा मद्विषयाः भक्तिः उद्धव येनांसि कृष्णशः न साधयति मां योगः न साङ्ख्यं धर्म उद्धव न स्वाध्यायः तपः त्यागः यथा भक्तिः मम ऊर्जिता भक्त्या अहम् एकया ग्राह्यः श्रद्धया आत्मा प्रियः सतां भक्तिः पुनाति मन्निष्ठा स्वपाकान् अपि सम्भवात् धर्मः सत्य दया उपेतः विद्या वा तपसा अन्विता मद्भक्त्या अपेतम् आत्मानं न सम्यक् प्रपुनातिः कथं विना रोमहर्षं द्रवता चेतसा विना आनन्द अश्रुकलया शुद्ध्येत् भक्त्या विना आशयः वाग्गद्गदा द्रवते यस्य चित्तं रुदति अभीक्ष्णं हसति क्वचित् च विलज्ज उद्घायति नृत्यते च मद्भक्तियुक्तः भुवनं पुनाति यथा अग्निना हेममलं जहाति ज्ञातं पुनः स्वं भजते च रूपम् आत्मा च कर्मानुशयं विधूय मद्भक्तियोगेन भजति अतो मां यथा यथा आत्मा परिमृज्यते असौ मत्पुण्यगाथा श्रवण अभिधानैः तथा तथा पश्यति वस्तु सूक्ष्मं चक्षुः यथा एव अञ्जनसंप्रयुक्तम् विषयान् ध्यायतः चित्तं विषयेषु विषज्यते माम् अनुस्मरतः चित्तं मयि एव प्रलीयते तस्मात् असद् अभिध्यानं यथा स्वप्नमनोरथं हित्वा मयि सम् आदत्स्व मनः मद्भावभावितं स्त्रीणां स्त्रीसङ्गिनां सङ्गं त्यक्त्वा दूरत आत्मवान् क्षेमे विविक्त आसीनः चिन्तयेत् माम् अतन्द्रितः न तथा अस्य भवेत् क्लेशः बन्धश्च अन्यप्रसङ्गतः योषित् सङ्गात् यथा पुंसः यथा तत्सङ्गिसङ्गतः उद्धव उवाच यथा त्वाम् अरविन्दाक्ष यादृशं वा यदात्मकं ध्यायेत् मुमुक्षोः एतत् मे ध्यानं त्वं वक्तुमर्हसि श्रीभगवानुवाच सम आसन आसीनः समकायः यथा सुखं हस्तौ उत्सङ्ग आदाय स्वनासाग्रकृत ईक्षणः प्राणस्य शोधयेत् मार्गं पूरकुम्भरेचकैः विपर्ययेणापि शनैः अभ्यसेत् निर्जित इन्द्रियः हृदि अविच्छिन्नम् ओङ्कारं घण्टानादं बिसोर्नवत्
प्राणेन उदीर्य तत्र अतः पुनः संवेशयेत् स्वरम् एवं प्रणवसंयुक्तं प्राणमेव अभ्यसेत् दशकृत्वः त्रिश्रवणं मासात् अर्वाक् जित अनिलः हृतपुण्डरीकम् अन्तस्थम् ऊर्ध्वनाळम् अधोमुखं ध्यात्वा ऊर्ध्वमुखम् उन्निद्रम् अष्टपत्रं सकर्णिकं कर्णिकायां न्यसेत् सूर्य सोम अग्नीन् उत्तरोत्तरं वह्निमध्ये स्मरेत् रूपं मम एतद्ध्यानमङ्गलं समं प्रशान्तं सुमुखं दीर्घचारु चतुर्भुजं सुचारु सुन्दरग्रीवं सुकपोलं शुचिस्मितं समानकर्णविन्यस्त स्फुरत्मकरकुण्डलं हेम अम्बरं घनश्यामं श्रीवत्स श्रीनिकेतनं शङ्खचक्र गदापद्म वनमाला विभूषितं नूपुरैः विलसत्पादं कौस्तुभप्रभयायुतं द्युमत्किरीटकटक कटिसूत्र अङ्गदायुधं सर्वाङ्गसुन्दरं हृद्यं प्रसादसुमुख ईक्षणं सुकुमारम् अभिध्यायेत् सर्वाङ्गेषु मनोददत् इन्द्रियाणि इन्द्रियार्थेभ्यः मनसा आकृष्य तन्मनः बुद्ध्या सारथिना धीरः प्रणयेत् मयि सर्वतः तत्सर्वव्यापकं चित्तम् आकृष्य एकत्र धारयेत् न अन्यानि चिन्तयेत् भूयः सुस्मितं भावयेत् मुखं तत्र लब्धपदं चित्तम् आकृष्य व्योम्नि धारयेत् तच्च त्यक्त्वा मद आरोहः न किञ्चित् अपि चिन्तयेत् एवं समाहितमतिः मामेव आत्मानमात्मनि विचष्टे मयि सर्वात्मन् ज्योतिः ज्योतिषि संयुतं ध्यानेन इत्थं सुतीव्रेण युञ्जतः योगिनः मनः संयास्यति आशु निर्वाणं द्रव्यज्ञानक्रियाब्रह्मः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् 11 स्कन्धे 14 श्रीहरये नमः। अथ 15 श्रीभगवानुवाच जितेन्द्रियस्य युक्तस्य जितश्वासस्य योगिनः मयि धारयतश्चेत उपतिष्ठन्ति सिद्धयः। उद्धव उवाच कया धारणया का स्वित् कथं स्वित् सिद्धिः अच्युत कति वा सिद्धयः ब्रूहि योगिनां सिद्धिदः भवान्। श्रीभगवानुवाच सिद्धयः 18 प्रोक्ताः धारणायोगपारगैः तासाम् 8 मत्प्रधानाः 10 एव गुणहेतवः अणिमा महिमा मूर्तेः लघिमा प्राप्तिः इन्द्रियैः प्राकाम्यं श्रुतदृष्टेषु शक्तिप्रेरणम् ईशिता गुणेषु असङ्गः वशिता यत्कामः तद् अवस्यति एताः मे सिद्धयः सौम्य 8 औत्पत्तिका मताः ऊर्मिमत्वं देहे अस्मिन् दूरश्रवणदर्शनं मनोजवः कामरूपं परकायप्रवेशनं स्वच्छन्दमृत्युः देवानां सह क्रीडा अनुदर्शनं यथा सङ्कल्पसंसिद्धिः आज्ञा प्रतिहता गतिः त्रिकालज्ञत्वम् अद्वन्द्वं परचित्तादि अभिज्ञता अग्नि अर्क अम्बु विषादीनां प्रतिष्ठम्भः अपराजयः एताः च उद्देशतः प्रोक्ताः योगधारणा सिद्धयः मया धारणया या स्यात् यथा वा स्यात् निबोध मे भूतसूक्ष्म आत्मनि मयि तन्मात्रं धारयेत् मनः अणिमानम् अवाप्नोति तन्मात्र उपासकः मम महति आत्मनि मयि परे यथा संस्थं मनो ददत् महिमानम् अवाप्नोति भूतानां च पृथक् पृथक् परमाणुमये चित्तं भूतानां मयि रञ्जयन् कालसूक्ष्मार्थतां योगी लघिमानम् अवाप्नुयात् धारयन् मयि अहं तत्त्वे मनः वैकारिके अखिलं सर्वेन्द्रियाणाम् आत्मत्वं प्राप्तिं प्राप्नोति मन्मनाः महति आत्मनि यः सूत्रे धारयेत् मयि मानसं प्राकाम्यं पारमेष्ट्यं मे विन्दते अव्यक्तजन्मनः विष्णौ त्रयदीश्वरे चित्तं धारयेत् कालविग्रहे स ईशित्वम् अवाप्नोति
प्राप्नोति क्षेत्रक्षेत्रज्ञचोदनां नारायणे तुरीय आख्ये भगवच्छब्दशब्दिते मनोमयी आददत् योगी मद्धर्मा वशिताम् इयात् निर्गुणे ब्रह्मणि मयि धारयन् विशदं मनः परमानन्दम् आप्नोति यत्र कामः अवसीयते श्वेतद्वीपपतौ चित्तं शुद्धे धर्ममये मयि धारयन् श्वेततां याति षड् ऊर्मिरहितः नरः मयि आकाश आत्मनि प्राणे मनसा घोषम् उद्वहन् तत्र उपलब्धा भूतानां हंसः वाचः शृणोति असौ चक्षुः त्वष्टरि संयोज्य त्वष्टारम् अपि चक्षुषि मां तत्र मनसा ध्यायन् विश्वं पश्यति सूक्ष्मदृक् मनोः मयि सुसंयोज्य देहं तदनुवायुना मद्धारणा अनुभावेन तत्र आत्मा यत्र वै मनः यदा मनः उपादाय यद्यद् रूपं बुभूषति तत्तद्भवेत् मनोरूपं मद्योगबलमाश्रयः परकायं विशन् सिद्धः आत्मानं तत्र भावयेत् पिण्डं हित्वा विशेत प्राणः वायुभूतः षडङ्ग्रिवत् पार्ष्णया आपीड्य बुधं प्राणं हि उदरकण्ठमूर्धसु आरोप्य ब्रह्मरन्ध्रेण ब्रह्म नीत्वा उत्सृजेत्तनुं विहरिष्यन् सुराक्रीडे मत्स्थं सत्वं विभावयेत् विमानेन उपतिष्ठन्ति सत्त्ववृत्तिः सुरस्त्रियः यथा सङ्कल्पयेत् बुद्ध्या यदा वा मत्परः पुमान् मयि सत्ये मनो युञ्जः तथा तत्सम् उप अश्नुते यो वै मद्भावमापन्नः ईशितुः वशितुः पुमान् कुतश्चित् न विहन्येत तस्य च आज्ञा यथा मम मद्भक्त्या शुद्धसत्त्वस्य योगिनः धारणाविदः तस्य त्रैकालिकी बुद्धिः जन्म मृत्यु उपबृंहिता अग्नि आदिभिः न हन्येत मुनेः योगमयं वपुः मद्योगश्रान्तचित्तस्य यादसाम् उदकं यथा मद्विभूतिः अभिध्यायन् श्रीवत्स अस्त्रविभूषिताः ध्वज आतपत्र व्यजनैः सह भवेत् अपराजितः उपासकस्य मामेवं योगधारणया मुनेः सिद्धयः पूर्वकथिताः उपतिष्ठन्ति अशेषतः जितेन्द्रियस्य दान्तस्य जितश्वास आत्मनः मुनेः मद्धारणां धारयतः का सा सिद्धिः सुदुर्लभा अन्तरायान् वदन्ति एता युञ्जतः योगम् उत्तमं मया सम्पद्यमानस्य कालक्षपणहेतवः जन्म ओषधि तपो मन्त्रैः यावतीः इह सिद्धयः योगेन आप्नोति ताः सर्वाः न अन्यैः योगगतिं व्रजेत् सर्वासामपि सिद्धीनां हेतुः पतिः अहं प्रभुः अहं योगस्य साङ्ख्यस्य धर्मस्य ब्रह्मवादिनाम् अहम् आत्मा आन्तरः बाह्यः अनावृतः सर्वदेहिनां यथा भूतानि भूतेषु बहिरन्तः स्वयं तथा इति श्रीमद्भागवते महापुराणे पारमहंससंहितायाम् 11 स्कन्धे 15 श्रीहरये नमः। अथ 16 उद्धव उवाच त्वं ब्रह्म परमं साक्षात् अनादि अन्तम् अपावृतं सर्वेषामपि भावानां त्राणस्थिति अप्यय उद्भवः उच्च अवचेषु भूतेषु दुर्ज्ञेयम् अकृतात्मभिः उपासते त्वां भगवान् याथा तथ्येन ब्राह्मणाः येषु च भावेषु भक्त्या त्वां परमर्षयः उपासीनाः प्रपद्यन्ते संसिद्धिं तद्वदस्व मे गूढश्चरसि भूतात्मा भूतानां भूतभावन न त्वां पश्यन्ति भूतानि पश्यन्तं मोहितानि ते याकाश्च भूमौ दिवि वैरसायां विभूतयः दिक्षु महाविभूतेः ताः मह्यम् आख्याहि अनुभाविताः ते नमामि ते तीर्थपद अङ्घ्रिपद्मं। श्रीभगवानुवाच एवमेतदहं पृष्टः प्रश्नं प्रश्नविदाम्बर युत्सुना विनशने सपत्नैः अर्जुनेन वै ज्ञात्वा ज्ञातिवदं गर्ह्यम् अधर्मं राज्यहेतुकं ततो निवृत्तः
हन्ता अहं हतो अयम् इति लौकिकः स तदा पुरुषव्याघ्रः युक्त्या मे प्रतिबोधितः अभ्यभाषत मामेवं यथा त्वं रणमूर्धनि अहम् आत्मा उद्धव अमीशां भूतानां सुहृत् ईश्वरः अहं सर्वाणि भूतानि तेषां स्थिति उद्भव अप्ययः अहं गतिः गतिमतां कालः कलयतामहं गुणानां चापि अहं साम्यं गुणिनी औत्पत्तिकः गुणः गुणिनाम् अपि अहं सूत्रं महतां च महान् अहं सूक्ष्माणम् अपि अहं जीवः दुर्जयानाम् अहं मनः हिरण्यगर्भः वेदानां मन्त्राणां प्रणवः त्रिवृत् अक्षराणाम् अकारः अस्मि पदानि छन्दसाम् अहम् इन्द्रो अहं सर्वदेवानां वसूनाम् अस्मि हव्यवाट् आदित्यानाम् अहं विष्णु रुद्राणां नीललोहितः ब्रह्मर्षीणां भृगुरहं राजर्षीणाम् अहं मनुः देवर्षीणां नारदो अहं हविर्दानी अस्मि धेनुषु सिद्धेश्वराणां कपिलः सुपर्णः अहं पतत्रिणां प्रजापतीनां दक्षो अहं पितॄणाम् अहम् अर्यमा मां विद्धि उद्धव दैत्यानां प्रह्लादम् असुरेश्वरं सोमं नक्षत्र ओषधीनां धनेशं यक्षरक्षसाम् ऐरावतं गजेन्द्राणां यादसां वरुणं प्रभुं तपतां द्युमतां सूर्यं मनुष्याणां च भूपतिम् उच्चैश्रवाः तुरङ्गाणां धातूनाम् अस्मि काञ्चनं यमः संयमतां चाहं सर्पाणाम् अस्मि वासुकिः नागेन्द्राणाम् अनन्तः अहं मृगेन्द्रः शृङ्गदंश्रिणाम् आश्रमाणाम् अहं तुर्यः वर्णानां प्रथमः अनग तीर्थानां स्रोतसां गङ्गा समुद्रः सरसाम् अहम् आयुधानां धनुः अहं त्रिपुरग्नः धनुष्मताम् दिष्णीयानाम् अस्मि अहं मेरुः गहनानां हिमालयः वनस्पतीनाम् अश्वत्थः ओषधीनाम् अहं यवः पुरोदसां वसिष्ठः अहं ब्रह्मिष्ठानां बृहस्पतिः स्कन्दः अहं सर्वसेनायाम् अग्रण्यां भगवान् अजः यज्ञानां ब्रह्मयज्ञो अहं व्रतानाम् अविहिंसनम् वायु अग्नि अर्क अम्बु वाक् आत्मा शुचीनाम् अपि अहं शुचिः योगानाम् आत्मसंरोधः मन्त्रः अस्मि विजिगीषताम् आन्वीक्षिकी कौशलानां विकल्पः ख्यातिवादिनां स्त्रीणां तु शतरूपा अहं पुंसां स्वायम्भुवः मनुः नारायणः मुनीनां च कुमारः ब्रह्मचारिणां धर्माणामस्मि सन्न्यासः क्षेमाणाम् बहिः मतिः गुह्यानां सूनृतं मौनं मिथुनानाम् अजस्तु अहम् संवत्सरः अस्मि अनिमिषां ऋतूनां मधुमाधवौ मासानां मार्गशीर्षो अहं नक्षत्राणां तदा अभिजित् अहं युगानां च कृतं धीराणां देवलः असितः द्वैपायनः अस्मि व्यासानां कवीनां काव्य आत्मवान् वासुदेवः भगवतां त्वं तु भागवतेषु अहं किं पुरुषाणां हनुमान् विद्याधराणां सुदर्शनः रत्नानां पद्मरागो अस्मि पद्मकोशः सुपेशसां कुशः अस्मि दर्भजातीनां गव्यम् आज्यं हविषु अहं व्यवसायिनाम् अहं लक्ष्मीः कितवानां चलग्रहः तितिक्षा अस्मि तितिक्षूणां सत्वं सत्त्ववताम् अहम् ओजः सखः बलवतां कर्मा अहं विद्धि सात्वतां नवमूर्तीनाम् आदिमूर्तिः अहं परां विश्वावसुः पूर्वचित्तिः गन्धर्व अप्सरसाम् अहं भूधराणाम् अहं स्थैर्यं गन्धमात्रम् अहं भुवः अपां रसश्च परमः तेजिष्ठानां विभावसुः प्रभा सूर्य इन्दुताराणां शब्दो अहं नवसप्परः ब्रह्मण्यानां बलिः अहं वीराणाम् अहमर्जुनः भूतानां स्थिति उत्पत्तिः अहं वै प्रतिसङ्क्रमः गति उक्ति
उत्सर्ग उपादानम् आनन्दस्पर्शलक्षणम् आस्वादश्रुति अवग्राणम् अहं सर्व इन्द्रियम् पृथ्वी वायु आकाशः आपः ज्योतिः अहं महान् विकारः पुरुषः अव्यक्तं रजः सत्त्वं तमः परम् अहम् एतत् प्रसङ्ख्यानं ज्ञानं तत्त्वविनिश्चयः मया ईश्वरेण जीवेन गुणेन गुणिना विना सर्वात्मना अपि सर्वेण न भावः विद्यते क्वचित् संख्यानां परम अणूनां कालेन क्रियते मया न तथा मे विभूतीनां सृजतः अंडानि कोटिशः तेजश्रीः कीर्तिः ऐश्वर्यं ह्रीः त्यागः सौभगं वीर्यं तितिक्षा विज्ञानं यत्र यत्र सह मे अंशकः एताः ते कीर्तिताः सर्वाः संक्षेपेण विभूतयः मनोविकाराः एव एते यथा वाचा अभिधीयते वाचं यच्च मनो यच्च प्राणान् यच्च इन्द्रियाणि च आत्मानम् आत्मना यच्च न भूयः कल्पसे अध्वने यः वै वाङ्मनसि सम्यक् असंयच्छन् धिया यतिः तस्य व्रतं तपः दानं स्रवति आमघट अम्बुवत् तस्मात् मनोवच प्राणान् नियच्चेत् मत्परायणः मद्भक्तियुक्तया बुद्ध्या ततः परिसमाप्यते इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् 11 स्कन्धे 16 श्रीहरये नमः। अथ 17 उद्धव उवाच यः त्वया अभिहितः पूर्वं धर्मः त्वद्भक्तिलक्षणः वर्णाश्रम आचारवतां सर्वेषां द्विपदाम् अपि यथा अनुष्ठीयमानेन त्वयि भक्तिः नृणां भवेत् स्वधर्मेण अरविन्दाक्ष तत्समाख्यातुम् अर्हसि पुरा किल महाबाहो धर्मं परमकं प्रभो यत्तेन हंसरूपेण ब्रह्मणे अभ्यात माधव स इदानीं सुमहता कालेन अमित्रकर्षण न प्रायः भविता मर्त्यलोके प्राग् अनुशासितः भक्ता कर्ता अविता न अन्यः धर्मस्य अच्युत ते भुवि सभायाम् अपि वैरिञ्च्यां यत्र मूर्तिधराः कलाः कर्त्रा अवित्रा प्रवक्त्रा च भवता मधुसूदन त्यक्ते महीतले देव विनष्टं कः प्रवक्ष्यति तत्त्वं नः सर्वधर्मज्ञ धर्मः त्वद्भक्तिलक्षणः यथा यस्य विधीयेत तथा वर्णय मे प्रभो। श्रीशुक उवाच इत्थं स्वभृत्य मुख्येन पृष्टः स भगवान् हरिः प्रीतः क्षेमाय मर्त्यानां धर्मान् आह सनातनम्। श्रीभगवानुवाच धर्म्यं येष तव प्रश्नः नैश्रेयसकरः नृणां वर्णाश्रम आचारवतां तम् उद्धव निबोध मे आदौ कृतयुगे वर्णाः नृणां हंस इति स्मृतः कृत्यकृत्याः प्रजाः जात्या तस्मात् कृतयुगं विदुः वेदः प्रणव एव अग्रे धर्मो अहं वृषरूपदृक् उपासते तपोनिष्ठाः हंसं मां मुक्तकिल्बिषाः त्रेतामुखे महाभाग प्राणात् मे हृदयात् त्रयी विद्या प्रादुर्भूतस्य अहमासं त्रिवृत्मकः विप्रक्षत्रियभिट् शूद्राः मुख बाहु ऊरुपादजाः वैराजात् पुरुषात् जाताः ये आत्म आचारलक्षणाः गृहाश्रमः जगनतः ब्रह्मचर्यं हृदो मम भक्षस्थानात् वनेवासः न्यासः शीर्ष्णे संस्थितः वर्णानामाश्रमाणां च जन्मभूमि अनुसारिणीः आसन् प्रकृतयः नृणां नीचैः नीच उत्तमोत्तमाः शमः दमः तपःशौचं सन्तोषशान्तिरार्जवं मुक्ति मद्भक्तिश्च दया सत्यं ब्रह्मप्रकृतयः तु इमाः तेजः बलं धृतिः शौर्यं तितिक्षा औदार्यम् उद्यमः
स्थैर्यं ब्रह्मण्यता ऐश्वर्यं क्षत्रप्रकृतयः तु इमाः आस्तिक्यं दाननिष्ठा च अदम्भः ब्रह्मसेवनम् अतुष्टिः अर्थ उपचयैः वैश्यप्रकृतयः तु इमाः शुश्रूषणं द्विजगवां देवानां चापि अमायया तत्र लब्धेन सन्तोषः शूद्रप्रकृतयस्तु इमाः अशौचम् अनृतं स्थेयं नास्तिक्यं शुष्कविग्रहः कामक्रोधश्च तर्षश्च स्वभावः अन्तेवसायिनाम् अहिंसा सत्यम् अस्तेयम् अकामक्रोधलोभथा भूतप्रियहिता इहा च धर्मो अयं सार्ववर्णिकः द्वितीयं प्राप्य अनुपूर्व्यात् जन्म उपनयनं द्विजः वसन् गुरुकुले दान्तः ब्रह्म अधीयीत च आहुतः मेकल अजिनदण्ड अक्ष ब्रह्मसूत्रकमण्डलोन् जटिलः अदौत्तदद् वासः अरक्तपीठः कुशान् ददत् स्नानभोजनहोमेषु जप उच्चारे च वाग्यतः न चिन्द्यात् न करोमाणि कच्छ उपस्थगतानि अपि रेतः न अवकिरेत् जातु ब्रह्मव्रतधरः स्वयम् अवकीर्णे अवगाह्य अप्सु यत असुः त्रिपदीं जपेत् अग्नि अर्क आचार्य गोविप्र गुरुवृद्ध सुरान् शुचिः समाहित उपासीत सन्ध्ये च यतवाग्जपन् आचार्यं मां विजानीयात् न अवमन्येत कर्हिचित् न मर्त्यबुद्ध्या असूयेत सर्वदेवमयः गुरुः सायं प्रातरुपानीय भैक्ष्यं तस्मै निवेदयेत् यच्च अन्यदपि अनुज्ञातम् उपयुञ्जीत संयतः शुश्रूषमाण आचार्यं सदा उपासीत नीचवत् यानशय्या आसनस्थानैः न अतिदूरे कृत अञ्जलिः एवं वृत्तः गुरुकुले वसेद् भोगविवर्जितः विद्या समाप्यते यावत् बिभ्रद्व्रतम् अखण्डितं यदि असौ छन्दसां लोकम् आरोक्ष्यन् ब्रह्मविष्टपं गुरवे विन्यसेद् देहं स्वाध्याय अर्थं बृहद्व्रतः अग्नौ गुरौ आत्मनि च सर्वभूतेषु मां परम् आपृथग्दीः उपासीत ब्रह्मवर्चस्वी अकल्मषः स्त्रीणां निरीक्षण स्पर्श संलाप श्वेलन आदिकं प्राणिनः मिति निभूतान् अग्रतः त्यजेत् शौचम् आचमनं स्नानं सन्ध्योपासनम् आर्जवं तीर्थसेवा जपः अस्पृश्य अभक्ष्य असम्भाष्य वर्जनम् सर्व आश्रम प्रयुक्तो अयं नियमः कुलनन्दन मद्भावः सर्वभूतेषु मनोवाक्काय संयमः एवं बृहद्व्रतधरः ब्राह्मणः अग्निरिवज्ज्वलन् मद्भक्तः तीव्रतपसा दग्धकर्म आशयः अमलः अथ अनन्तरम् आवेक्ष्यन् यथा जिज्ञासित आगमः गुरवे दक्षिणां दत्त्वा स्नायात् गुरु अनुमोदितः गृहं वनं वा उपविशेत् प्रव्रजेत् वा द्विजोत्तमः आश्रमात् आश्रमं गच्छेत् न अन्यथा मत्परः चरेत् गृहार्थी सदृशीं भार्याम् उद्वहेत् अजुगुप्सितां यवीयसीं तु वयसा तां सवर्णाम् अनुक्रमात् इज्य अध्ययन दानानि सर्वेषां च द्विजन्मनां प्रतिग्रहः अध्यापनं च ब्राह्मणस्य एव याजनं प्रतिग्रहं मन्यमानः तपस्तेजो यशोनुदम् अन्याभ्याम् एव जीवेत शिलैः वा दोषदृक्तयोः ब्राह्मणस्य हि देहो अयं क्षुद्रकामाय न इष्यते कृश्राय तपसे च इह प्रेत्य अनन्तसुखाय च
शिलोञ्च वृत्त्या परितुष्टचित्तः धर्मं महान्तं विरजं जुषाणः मयि अर्पितात्मा गृह एव तिष्ठन् न अतिप्रसक्तः सम् उपैति शान्तिं समुद्धरन्ति ये विप्रं सीदन्तं मत्परायणं तान् उद्धरिष्ये न चिरात् आपद्भ्यः नौरिव अर्णवात् सर्वाः समुद्धरेत् राजा पितेव व्यसनात् प्रजाः आत्मानम् आत्मना धीरः यथा गजपतिः गजान् एवं विधः नरपतिः विमानेन अर्कवर्चसा विधूय इह अशुभं कृष्णम् इन्द्रेण सह मोदते सीदन् विप्रः वणिक्वृत्या पण्यैः एव आपदं तरेत् खड्गेन वा आपद आक्रान्तः न श्ववृत्त्या कथञ्चन वैश्यवृत्त्या तु राजन्यः जीवेत् मृगयया आपदि चरेत् वा विप्ररूपेण न श्ववृत्त्या कथञ्चन शूद्रवृत्तिं भजेत् वैश्यः शूद्रः कारुकटक्रियां कृष्णात् मुक्तः न गर्ह्येण वृत्तिं लिप्सेथ कर्मणा वेद अध्याय स्वदा स्वाहा बलि अन्यादैः यथा उदयं देवर्षि पितृभूतानि मद्रूपाणि अन्वहं यजेत् यदृच्छया उपपन्नेन शुक्लेन उपार्जितेन वा धनेन आपीडयन् भृत्यान् न्यायेन एव आहरेत् क्रतून् कुटुम्बेषु न सज्जेत न प्रमाद्येत कुटुम्बी अपि विपश्चित् नश्वरं पश्येत् अदृष्टम् अपि दृष्टवत् पुत्रदारा आप्तबन्धूनां सङ्गमः पान्तसङ्गमः अनुदेहं वियन्ति एते स्वप्नः निद्रा अनुगः यथा इत्थं परिमृशन् मुक्तः गृहेषु अतिथिवत् वसन् न गृहैः अनुबध्येत निर्ममः निरहङ्कृतः कर्मभिः गृहमेदीयैः इष्ट्वा मामेव भक्तिमान् तिष्ठेद्वनं वा उपविशेत् प्रजावान् वा परिव्रजेत् यस्तु आसक्तमतिः गृहे गेहे पुत्रवित्त ऐषणा आतुरः स्त्रैणः कृपणदीः मूढः मम अहम् इति बध्यते अहो मे पितरौ वृद्धौ भार्या बालात्मजा आत्मजाः अनाथाः मामृते दीनाः कथं जीवन्ति दुःखिताः एवं गृहाशय आक्षिप्तहृदयः मूढधीः अयम् अतृप्तः तान् अनुध्यायन् मृतः अन्धं विशते तमः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् 11 स्कन्धे 17 श्रीहरये नमः। अथ 18 श्रीभगवानुवाच वनं विविक्षुः पुत्रेषु भार्यां न्यस्य सहैव वा वन एव वसेत् शान्तः तृतीयं भागमायुषः कन्दमूलफलैवन्यैः मेद्यैः वृत्तिं प्रकल्पयेत् वसीत वल्कलं वासः तृण पर्ण अजिनानि च केश रोम नख श्मश्रु मलानि बिभ्रियाद्दतः न दावेत् अप्सु मज्जेत् त्रिकालं स्तण्डिलेशयः ग्रीष्मे तप्येत पञ्चाग्नीन् वर्षासु आसारषाट् जले आकण्ठमग्नः शिशिरे एवं वृत्तः तपश्चरेत् अग्निपक्वं सम् अश्नीयात् कालपक्वम् अथापि वा उलूकल अश्मकुट्टः वा दन्त उलूकल एव वा स्वयं सञ्चिनुयात् सर्वम् आत्मनः वृत्तिकारणं देशकाल बल अभिज्ञः न आददीत् अन्यदा आहृतम् वैन्यैः चरुपुरोडाशैः निर्वपेत कालचोदितान् न तु श्रौतेन पशुना मां यजेत वन आश्रमे अग्निहोत्रं च दर्शश्च पूर्णमासश्च पूर्ववत् चातुर्मास्यानि च मुनेः आम्नाथानि च नैगमैः एवं चीर्णेन तपसा मुनिः दमनिसन्ततः मां तपोमयम् आराध्य ऋषिलोकात् उपैति मां यस्तु एतत् कृष्टतः चीर्णं तपः निःश्रेयसं महत् कामाय अल्पीयसे युज्यात्
बालिशः को अपरः ततः यदा असौ नियमे अकल्पः जरया जातवे पतुः आत्मनि अग्निं समारोप्य मच्चित्तः अग्निं समाविशेत् यदा कर्म विपाकेषु लोकेषु निरय आत्मसु विरागः जायते सम्यक् न्यस्त अग्निः प्रव्रजेत् ततः इष्ट्वा यथा उपदेशं मां दत्त्वा सर्वस्वं ऋत्विजे अग्निं स्वप्राण आवेश्य निरपेक्षः परिव्रजेत् विप्रस्य वै सन्न्यसतः देवाः दारादिरूपिणः विघ्नान् कुर्वन्ति अयं हि अस्मान् आक्रम्य संयात् परं बिभ्र्यात् चेत् मुनिः वासः कौपीन आचादनं परं त्यक्तं न दण्डपात्राभ्याम् अन्यत् किञ्चित् अनापदि दृष्टिपूतं न्यसेत्पादं वस्त्रपूतं पिबेज्जलं सत्यपूतां वदेत् वाचं मनःपूतं समाचरेत् मौन अनीह अनिल आयामाः दण्डाः वाग्देह चेतसां न हि एते यस्य सन्ति अङ्गवेणुभिः न भवेत् यतिः भिक्षां चतुर्षु वर्णेषु विगर्ह्यान् वर्जयञ्चरेत् सप्त आगारान् असङ्क्लृप्तान् तुष्येत् लब्धेन तावता बहिः जलाशयं गत्वा तत्र उपस्पृश्य वाग्यतः विभज्य पावितं शेषं भुञ्जीत अशेषम् आहृतम् एकः चरेत् महीं एतां निस्सङ्गः संयत इन्द्रियः आत्मक्रीडः आत्मरतः आत्मवान् समदर्शनः विविक्तक्षेमशरणः मद्भाव विमलाशयः आत्मानं चिन्तयेत् एकम् अभेदेन मया मुनिः अन्वीक्षेत आत्मनः बन्धं मोक्षं च ज्ञाननिष्ठया बन्धः इन्द्रियविक्षेपः मोक्षः येषां च संयमः तस्मात् नियम्य षड्वर्गं मद्भावेन चरेत् मुनिः विरक्तः क्षुल्लकामेभ्यः लब्ध्वा आत्मनि सुखं महत् पुरग्रामव्रजान् सार्तान् भिक्षार्थं प्रविशन् चरेत् पुण्यदेश सरिच्छैल वन आश्रमवती महीं वानप्रस्थाश्रमपदेषु अभीक्ष्णं वैक्ष्यम् आचरेत् संसिद्ध्यति आशु असम्मोहः शुद्धसत्त्वः शिला अन्धसा न एतद्वस्तुतया पश्येत् दृश्यमानं विनश्यति असक्तचित्तः विरमेत् इह अमुत्र चिकीर्षितात् यद् एतद् आत्मनि जगत् मनोवाक् प्राणसंहृतं सर्वं माया इति तर्केण स्वस्थः त्यक्त्वा न तत् स्मरेत् ज्ञाननिष्ठः विरक्तः वा मद्भक्तः वा अनपेक्षकः स लिङ्गान् आश्रमान् त्यक्त्वा चरेत् अविधिगोचरः बुधः बालकवत् क्रीडेत् कुशलः जडवच्चरेत् वदेत् उन्मत्तवत् विद्वान् गोचर्यां नैगमश्चरेत् वेदवादरतः न स्यात् न पाखण्डी न हैतुकः शुष्कवादविवादेन कञ्चित् पक्षं सम् आश्रयेत् न उद्विजेत् जनाद्धीरः जनं च उद्विजेत् न तु अतिवादान् स्थितिच्छेथ न अवमन्येत कञ्चन देहमुद्दिश्य पशुवत् वैरं कुर्यात् न केनचित् एकः एव परो हि आत्मा भूतेषु आत्मनि अवस्थितः यथा इन्दुः उदपात्रेषु भूतानि एकात्मकानि च अलब्ध्वा न विषीदेत काले काले अशनं क्वचित् लब्ध्वा न हृष्येत धृतिमान् उभयं दैवतन्त्रितम् आहारार्थं समईहेत युक्तं तत् प्राणधारणं तत्त्वं विमुच्यते येतेन तद्विज्ञाय विमुच्यते यदृच्छया उपपन्न अन्नम् आद्यात् श्रेष्ठम् उत अपरं
तथा वासः तथा शय्यां प्राप्तं भजेत् मुनिः शौचम् आचमनं स्नानं न तु चोदनयाचरेत् अन्यांश नियमान्यानि यथा अहं लीलया ईश्वरः न हि तस्य विकल्प आख्या या च मद्वीचया हता आदेह अन्तात् क्वचित् ख्यातिः ततः सम्पद्यते मया दुःख उदर्केषु कामेषु जातनिर्वेद आत्मवान् अजिज्ञासितम् अधर्मः गुरुं मुनिम् उपाव्रजेत् तावत् परिचरेत् भक्तः श्रद्धावान् अनसूयकः यावत् ब्रह्म विजानीयात् मामेव गुरुमादृतः यस्तु असंयत षड्वर्गः प्रचण्ड इन्द्रियसारथिः ज्ञानवैराग्यरहितः त्रिदण्डम् उपजीवति सुरान् आत्मानमात्मस्थं निह्नुते मां च धर्मः अविपक्वकषायः अस्माद् अमुष्यात् च विहीयते भिक्षोः धर्मः शमः अहिंसा तप ईक्षा वनौकसः गृहिणः भूतरक्षा इज्या द्विजस्य आचार्यसेवनं ब्रह्मचर्यं तपःशौचं सन्तोषः भूतसौहृदं गृहस्थस्य अपि ऋतौ गन्तुः सर्वेषां मदुपासनम् इति मां यः स्वधर्मेण भजन् नित्यम् अनन्यभाक् सर्वभूतेषु मद्भावः मद्भक्तिं विन्दते दृढां भक्त्या उद्धव अनपायिन्या सर्वलोकमहेश्वरं सर्व उत्पत्ति अप्ययं ब्रह्म कारणं माम् उपयाति सः इति स्वधर्म निर्निक्त सत्वः निर्ज्ञातमद्गतिः ज्ञानविज्ञानसम्पन्नः न चिरात् सम् उपैति मां वर्णाश्रमवतां धर्म एष आचारलक्षणः स एव मद्भक्तियुतः निःश्रेयसकरः परः एतत्ते अभिहितं साधो भवान् पृच्छति यच्च मां यथा स्वधर्मसंयुक्तः भक्तः मां समीयात् परम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् 11 स्कन्धे 18 श्रीहरये नमः। अथ 19 श्रीभगवानुवाच यो विद्याश्रुतसम्पन्न आत्मवान् न अनुमानिकः मायामात्रम् इदं ज्ञात्वा ज्ञानं च मयि सन्न्यसेत् ज्ञानिनः तु अहमेव इष्टः स्वार्थः हेतुः च सम्मतः स्वर्गश्चैव अपवर्गश्च न अन्यः अर्थः मदृते प्रियः ज्ञानविज्ञानसंसिद्धाः पदं श्रेष्ठं विदुः मम ज्ञानी प्रियतमः अतः मे ज्ञानेन असौ बिभर्ति मां तपस्तीर्थं जपोदानं पवित्राणि इतराणि च न अलं कुर्वन्ति तां सिद्धिं या ज्ञानकलया कृता तस्मात् ज्ञानेन सहितं ज्ञात्वा स्व आत्मानम् उद्धव ज्ञानविज्ञानसम्पन्नः भज मां भक्तिभावितः ज्ञानविज्ञानयज्ञेन मामिष्ट्वा आत्मानमात्मनि सर्वयज्ञपतिं मां वै संसिद्धिं मुनयः अगमन् त्वयि उद्धव आश्रयति यः त्रिविधः विकारः मायान्तरापतति न आदि अपवर्गयोः यत् जन्मादयः अस्य यद् अमि तव तस्य किं स्युः आद्यन्तयोः यद् असतः अस्ति तदेव मध्ये। उद्धव उवाच ज्ञानं विशुद्धं विपुलं यथा एतत् वैराग्यविज्ञानयुतं पुराणम् आख्याहि विश्वेश्वर विश्वमूर्ते त्वद्भक्तियोगं च मद्विमृग्यं तापत्रयेण अभिगतस्य घोरे सन्तप्यमानस्य भव अध्वनि ईश पश्यामि न अन्यत् शरणं तव अङ्घ्रि द्वन्द्वत् आतपत्रात् अमृत अभिवर्षात् दृष्टं जनं सम्पतितं बिले अस्मिन् काल अहिना क्षुद्र सुख उरु तर्षं समुद्धरयेनं कृपया आपवर्गैः वचोभिः आसिञ्च महानुभाव। श्री भगवानुवाच इत्थम् एतत् पुरा राजा भीष्मं धर्मभृताम्बरम् अजातशत्रुः पप्रच सर्वेषां नः अनुशृण्वतां निवृत्ते भारते युद्धे सुमखत् निधन
सुहृत् निधन विह्वलः श्रुत्वा धर्मान् बहून् पश्चात् मोक्षधर्मान् अपृच्छत तानहं ते अभिदास्यामि देवव्रतमुखात् श्रुतान् ज्ञानवैराग्य विज्ञान श्रद्धा भक्ति उपबृंहितान् न एव एकादश पञ्चत्रीन् भावान् भूतेषु येन वै ईक्षेत अर्थकम् ईक्षेत अत एकमपि येषु तत् ज्ञानं मम निश्चितम् एतदेव हि विज्ञानं न तथा एकेन येन यत् स्थिति उत्पत्ति अप्ययान् पश्येत् भावानां त्रिगुणात्मनाम् आदौ अन्ते च मध्ये च सृज्यात् सृज्यं यद् अन्वियात् पुनः तत्प्रति संक्रामे यत् शिष्येथ तदेव सत् श्रुतिः प्रत्यक्षं ये ऐतिह्यम् अनुमानं चतुष्टयं प्रमाणेषु अनवस्थानात् विकल्पात् स विरज्यते कर्मणां परिणामित्वात् आविरिञ्चात् अमङ्गलं विपश्चित् नश्वरं पश्येत् अदृष्टम् अपि दृष्टवत् भक्तियोगः पुरा एव उक्तः प्रीयमाणाय ते अनग पुनश्च कथयिष्यामि मद्भक्तेः कारणं परं श्रद्धा अमृतकथायां मे शश्वत् मद अनुकीर्तनं परिनिष्ठा च पूजायां स्तुतिभिः स्तवनं मम आदरः परिचर्यायां सर्वाङ्गैः अभिवन्दनं मद्भक्तपूजा अभ्यधिका सर्वभूतेषु मन्मतिः मदर्थेषु अङ्गचेष्टा च वचसा मद्गुणईरणं मयि अर्पणं च मनसः सर्वकामविवर्जनं मदर्थे अर्थपरित्यागः भोगस्य च सुखस्य च इष्टं दत्तं हुतं जप्तं मदर्थं यद्व्रतं तपः एवं धर्मैः मनुष्याणाम् उद्धव आत्मनिवेदिनां मयि सञ्जायते भक्तिः को अन्यः अर्थः अस्य अवशिष्यते यदा आत्मनि अर्पितं चित्तं शान्तं सत्त्व उपबृंहितं धर्मं ज्ञानं स वैराग्यम् ऐश्वर्यं च अभिपद्यते यदर्पितं तद् विकल्पे इन्द्रियैः परिधावति रजस्वलं च असत्निष्ठं चित्तं विद्धि विपर्ययं धर्मः मद्भक्तिकृत् प्रोक्तः ज्ञानं च एकात्म्य दर्शनं गुणेषु असङ्गः वैराग्यम् ऐश्वर्यं च अणिमादयः उद्धव उवाच यमः कतिविधः प्रोक्तः नियमः वा अरिकर्षण कः शमः को दमः कृष्ण का तितिक्षा धृतिः प्रभो किं दानं किं तपः शौर्यं किं सत्यं ऋतम् उच्यते कः त्यागः किं धनं च इष्टं को यज्ञः का च दक्षिणा पुंसः किं सिद्बलं श्रीमन् भगः लाभश्च केशव का विद्या ह्रीः परा का श्रीः किं सुखं दुःखमेव च कः पण्डितः कश्च मूर्खः कः पन्था उत्पतश्च कः स्वर्गः नरकः कः स्वित् को बन्धुः उत किं गृहं कः आढ्यः को दरिद्रः वा कृपणः कः ईश्वरः एतान् प्रश्नान् मम ब्रूहि विपरीतांश्च सत्पते श्रीभगवानुवाच अहिंसा सत्यम् अस्तेयम् असङ्गः ह्रीः असञ्चयः आस्तिक्यं ब्रह्मचर्यं च मौनं स्थैर्यं क्षमा भयं शौचं क्षमा अभयं शौचं जपः तपोहोमः श्रद्धा आतिथ्यं मदर्चनं तीर्थाटनं परार्थ ईहा तुष्टिः आचार्यसेवनम् एते यमाः स नियमाः उभयोः द्वादश स्मृताः पुंसामुपासिताः तात यथा कामं दुहन्तिः शमः मन्निष्ठता बुद्धेः दमः इन्द्रियसंयमः तितिक्षा दुःखसम्मर्शः जिह्वा उपस्थजयः धृतिः दण्डन्यासः परं दानं कामत्यागः तपस्मृतं स्वभावविजयः शौर्यं सत्यं च समदर्शनं ऋतं च सुनृता वाणी कविभिः परिकीर्तिता कर्मसु असङ्गमः शौचं त्यागः सन्न्यास उच्यते धर्म इष्टं धनं नृणां यज्ञः अहं भगवत्तमः दक्षिणाज्ञानसन्देशः प्राणायामः परं बलं भगो मे ऐश्वरो भावः लाभः मद्भक्तिरुत्तमः विद्या आत्मनि विदा अबाधः जुगुप्सा ह्रीः आकर्मसु
श्रीः गुणाः नैरपेक्ष्याद्याः सुखं दुःख सुख अत्ययः दुःखं काम सुख अपेक्षा पण्डितः बन्धमोक्षवित् मूर्खः देहादि अहं बुद्धिः पन्था मन्निगमः स्मृतः उत्पतश्चित्तविक्षेपः स्वर्गः सत्त्वगुण उदयः नरकः तम् उन्नाहः बन्धुः गुरुः अहं सखे गृहं शरीरं मानुष्यं गुणाढ्यः हि आढ्य उच्यते दरिद्रः यः तु असन्तुष्टः कृपणः यो अजितेन्द्रियः गुणेषु असक्तधीः ईशः गुणसङ्गः विपर्ययः एते उद्धव ते प्रश्नाः सर्वे साधुनिरूपिताः किं वर्णितेन बहुना लक्षणं गुणदोषयोः गुणदोषदृशी दोषः गुणः तु उभयवर्जितः इति श्रीमद्भागवते महापुराणे पारमहंस संहितायाम् 11 स्कन्धे 19विंशोऽध्यायः। श्रीहरये नमः। अथ 20ोऽध्यायः। उद्धव उवाच विधिश्च प्रतिषेधश्च निगमः हि ईश्वरस्य ते अवेचते अरविन्दाक्ष गुणं दोषं च कर्मणां वर्णाश्रम विकल्पं च प्रतिलोम अनुलोमजं द्रव्य देश वयकालान् स्वर्गं नरकमेव च गुणदोष विदादृष्टिम् अंतरेण वचस्तव निःश्रेयसं कथं नृणां निषेध विधि लक्षणं पितृदेव मनुष्याणां वेदश्चक्षुः तव ईश्वर श्रेयस्तु अनुपलब्धे अर्थे साध्य साधनयोः अपि गुणदोष विदादृष्टिः निगमात् ते न हि स्वतः निगमेन अपवादश्च विदायाः इति भ्रमः। श्रीभगवानुवाच योगः त्रयः मया प्रोक्ताः नृणां श्रेय विदित्सया ज्ञानं कर्म च भक्तिश्च न उपायः अन्यः अस्ति कुत्रचित् निर्विण्णानां ज्ञानयोगः न्यासिनां इह कर्मसु तेषु अनिर्विण्णचित्तानां कर्मयोगस्तु कामिनां यदृच्छया मत्कथादौ जातश्रद्धस्तु यः पुमान् न निर्विण्णः न अतिसक्तः भक्तियोगः अस्य सिद्धिदः तावत् कर्माणि कुर्वीत न निर्विद्येत यावता मत्कथाश्रवणादौ वा श्रद्धा यावत् न जायते स्वधर्मस्थः यजन्यज्ञैः अनाशीः काम उद्धव न याति स्वर्गनरकौ यदि अन्यत् न समाचरेत् अस्मिन् लोके वर्तमानः स्वधर्मस्थः अनघः शुचिः ज्ञानं विशुद्धम् आप्नोति मद्भक्तिं वा यदृच्छया स्वर्गिणः अपि एतम् इच्छन्ति लोकं निरयिणः तथा साधकं ज्ञानभक्तियोगाभ्याम् उभयं तद् असाधकम् न नरः स्वर्गतिं काङ्क्षेत नारकीं वा विचक्षणः न इमं लोकं च काङ्क्षेत देह आवेशात् प्रमाद्यति एतद्विद्वान् पुरा मृत्योः अभवाय घटेत सः अप्रमत्तः इदं ज्ञात्वा मर्त्यम् अपि अर्थसिद्धिदं छिद्यमानं यमैः एतैः कृतनीडं वनस्पतिं खगः स्वकेतम् उत्सृज्य क्षेमं याति हि आलम्पटः अहोरात्रैः छिद्यमानं बुद्ध्वा आयुः भयवेपतुः मुक्तसङ्गः परं बुद्ध्वा निरीहः उपशाम्यति नृदेहमाद्यं सुलभं सुदुर्लभं प्लवं सुकल्पं गुरुकर्णधारं मया अनुकूलेन नभस्वता ईरितं पुमान् भवाब्धिं न तरेत् स आत्मः यदा आरम्भेषु निर्विण्णः विरक्तः संयत इन्द्रियः अभ्यासेन आत्मनः योगी धारयेत् अचलं मनः धार्यमाणं मनः यर्हि भ्राम्यत् आशु अनवस्थितं तन्द्रितः अनुरोधेन मार्गेण आत्मवशं नयेत् मनोगतिं न विसृजेत् जितप्राणः जित इन्द्रियः सत्त्वसम्पन्नया बुद्ध्या मन आत्मवशं नयेत् एष वै परमो योगः मनसः सङ्ग्रहः स्मृतः हृदयज्ञत्वम् अन्विच्छन् दम्यसि एव पर्वतः मुहुः सांख्येन सर्वभावानां प्रतिलोम अनुलोमतः भव अप्ययौ अनुध्यायेत् मनः यावत् प्रसीदति निर्विण्णस्य विरक्तस्य पुरुषस्य उक्तवेदिनः मनः त्यजति दौरात्म्यं चिन्तितस्य अनुचिन्तया यमादिभिः योगपतैः आन्वीक्षिक्या च विद्यया
मम अर्चा उपासनाभिः वा न अन्यैः योग्यं स्मरेत् मनः। यदि कुर्यात् प्रमादेन योगी कर्म विगर्हितं या योगेन एव दहेत् अम्हः न अन्यत् तत्र कदाचन। स्वे स्वे अधिकारे या निष्ठा स गुणः परिकीर्तितः। कर्मणां जाति अशुद्धानाम् अनेन नियमः कृतः। गुणदोषविधानेन सङ्गानां त्याजन इच्छया जातश्रद्धः मत्कथासु निर्विण्णः सर्वकर्मसु। वेद दुःखात्मकान् कामान् परित्यागे अपि अनीश्वरः। ततो भजेत मां प्रीतः श्रद्धालुः दृढनिश्चयः। जुषमानश्च तान् कामान् दुःख उदर्कांश्च गर्हयन्। प्रोक्तेन भक्तियोगेन भजतः माम् असकृत्मुनेः। कामाः हृदयाः नश्यन्ति सर्वे मयि हृदि स्थिते। विद्यते हृदयग्रन्थिः छिद्यन्ते सर्वसंशयाः। क्षीयन्ते च अस्य कर्माणि मयि दृष्टे अखिलात्मनि। तस्मात् मद्भक्तियुक्तस्य योगिनः वै मदात्मनः न ज्ञानं न च वैराग्यं प्रायः श्रेयो भवेतिह। यत्कर्मभिः यत्तपसा ज्ञानवैराग्यतश्च यत् योगेन दानधर्मेण श्रेयोभिः इतरैरपि सर्वं मद्भक्तियोगेन मद्भक्तः लभते अञ्जसा। स्वर्ग अपवर्गं मद्धाम कथञ्चित् यदि वाञ्छति न किञ्चित् साधवः धीराः भक्ताः हि एकान्तिनः मम। वाञ्छति अपि मया दत्तं कैवल्यम् अपुनर्भवं नैरपेक्ष्यं परं प्राहुः निःश्रेयसम् अनल्पकं। तस्मात् निराशिषः भक्तिः निरपेक्षस्य मे भवेत्। न मयि एकान्तभक्तानां गुणदोष उद्भवा गुणाः साधूनां समचित्तानां बुद्धेः परम् उपेयुषाम्। एवमेतान् मया आदिष्टान् अनुतिष्ठन्ति मे पतः क्षेमं विन्दन्ति मत्स्थानं यद्ब्रह्म परमं विदुः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् 11 स्कन्धे 20 अध्यायः। श्रीहरये नमः।